Why should you subscribe to this video channel? Because once you subscribe to my channel, any new videos that I publish will show up in your subscriptions feed. How do I subscribe to this channel? It's easy. Just press the red button right at the bottom of this video. Does it cost money to subscribe? No, it's absolutely free and will always remain free. It's always nice to share the good things in life. So do share this channel link with all your friends and relatives. Happy chanting! Srimad Bhagavate Dashamaskandhe Atha Shashtitamodhyayaka Shri Shuka Uvacha Karhi Chit Sukhamasinam Swatalpastam Jagadgurum पतिं पर्यचरत् भैष्मी व्यजनेन सखी जनैः यस्त्वेतत् लीलया विश्वं सृजत्यत्यवतीश्वरः स हि जातः स्वसेतूनां गोपीथाय यदुष्वजः तस्मिन्नन्तर्गृहे भ्राजत् मुक्तादामविलम्बिना विराजिते वितानेन दीपैर्मणिमयैरपि मल्लिकादामभिपुष्पैः द्विरेपकुलनादितैः जालरन्ध्रप्रविष्टैश्च गोभिश्चन्द्रमसोमलैः पारिजातवनामोद वायुनोद्यानशालिना धूपैरगुरुजैराजन् जालरन्ध्रविनिर्गतैः पयप्पेन निभे शुभ्रे पर्यङ्के कशिपूत्तमे उपतस्ते सुखासीनं जगतामीश्वरं पतिं वालव्यजनमादाय रत्नदण्डं सखीकरात् तेन विजयति देवी उपासाञ्चक्रईश्वरम् सोपाच्युतं कोणयति मणिनूपुराभ्यां रेजेङ्गुलीयवलयव्यजनाग्रहस्ता वस्त्रान्तगूढकुचकुङ्कुमशोणहार भासानितम्बधृतया च पराध्यकाञ्च्या तां रूपिणीं श्रियमनन्यगतिं निरीक्ष्य या लीलया धृततनोरनुरूपरूपा प्रीतस्मयन्नलककुण्डलनिष्ककण्ठ वक्त्रोल्लसत्स्मितसुधां हरिराभभाषे श्रीभगवानुवाच राजपुत्रीप्सिता भूपैः लोकपालविभूतिभिः महानुभावैः श्रीमद्भिः रूपौदार्यबलोर्जितैः तान् प्राप्तानर्थिनो हित्वा चैद्यादीन् स्मरदुर्मदान् दत्ता भ्रात्रा स्वपित्रा च कस्मान्नो ववृषे समान् राजभ्यो बिभ्यत सुब्रूः समुद्रं शरणं गतान् बलवद्भिकृतद्वेषान् प्रायस्त्यक्तनृपासनान् अस्पष्टवर्त्मनां पुंसाम् अलोकपतमीयुषाम् आस्थिता पदवीं सुब्रूः प्रायसीदन्ति योषितः निष्किञ्चना वयं शश्वत् निष्किञ्चन जनप्रियाः तस्मात् प्रायेण न ह्याड्या मां भजन्ति सुमध्य मे ययोरात्मसमं वित्तं जन्मैश्वर्या कृतिर्भवः तयोर्विवाहो मैत्री च नोत्तमाधमयो क्वचित् वैधर्व्ये तदविज्ञाय त्वया दीर्घसमीक्षया वृता वयं गुणैर्हीनाः भिक्षुभिश्लाघिता मुधा अथात्मनोऽनुरूपं वै भजस्व क्षत्रियर्षभं येन त्वमाशिषः सत्या इहामुत्र च लप्स्यसे चैद्यशाल्वजरासन्ध दन्तवक्त्राधयो नृपाः
मम द्विषन्ति वामोरु रुक्मी चापि तवाग्रजः तेषां वीर्यमदान्धानां दृप्तानां स्मयनुत्तये आनीतासि मया भद्रे तेजोपहरता सताम् उदासीना वयं नूनं नस्त्रपत्यार्थकामुकाः आत्मलब्ध्या स्महे पूर्णाः गेहयोर्ज्योतिरक्रियाः श्रीशुक उवाच एतावदुक्त्वा भगवान् आत्मानं वल्लभामिव मन्यमानामविश्लेषात् तद्धर्पग्न उपारमत् इति त्रिलोके शपतेस्तदात्मनः प्रियस्य देव्यश्रुतपूर्वमप्रियम् आश्रित्य भीता हृदि जात वेपतुः चिन्तां दुरन्तां रुदति जगामः पदासु जातेन नखारुणश्रिया भुवं लिखन्त्यश्रुभिरञ्जनासितैः आसिञ्चति कुङ्कुमरूषितौ स्तनौ तस्तावधो मुख्यति दुःखरुद्धवाक् तस्यासु दुःखभयशोकविनष्टबुद्धेः हस्ताच्छ्लदद्वलयतो व्यजनं पपात देहश्च विक्लवधियः सहसैव मोह्यन् रम्भेव वायुविहता प्रविकीर्य केशान् तद्दृष्ट्वा भगवान् कृष्णः प्रियाया प्रेमबन्धनम् हास्यप्रौढिमजानन्त्याः करुणसोन्वकम्पत पर्यङ्कादवरुह्याशु तामुत्थाप्य चतुर्भुजः केशान् समुह्य तद्वक्त्रम् प्रामृजत् पद्मपाणिना प्रमृज्याश्रुकले नेत्रे स्तनौ चोपहतौ शुचा आश्लिष्य बाहुना राजन् अनन्यविषयां सतीं सान्त्वयामास सान्त्वज्ञः कृपया कृपणां प्रभुः हास्यप्रौढिभ्रमच्चित्ताम् अतदर्हां सतां गतिः श्रीभगवानुवाच मामा वैदर्भ्यसूयेथा जाने त्वां मत्परायणाम् त्वद्वच श्रोतुकामेन श्वेल्या चरितमङ्गने मुखं च प्रेम संरम्भ स्फुरिताधरमीक्षितुं कटाक्षेपारुणापाङ्गं सुन्दरभ्रुकुटीतटम् अयं हि परमो लाभो गृहेषु गृहमेधिनां यन्नर्मैर्नीयते या मद प्रियया भीरुभामिनी श्रीशुक उवाच सैवं भगवता राजन् वैदर्भी परिसान्त्विता ज्ञात्वा तत्परिहासोक्तिं प्रियत्यागभयं जहौ बभाष ऋषभं पुंसां वीक्षन्ती भगवन्मुखं सौव्रीडहासरुचिरस्निग्धापाङ्गेन भारत रुक्मिण्युवाच नन्वेवमेतदरविन्दविलोचनाः यद्वै भवान् भगवतो सदृशी विभुम्नः क्व स्वे महिम्न्यभिरतो भगवां स्त्रधीशः क्वाहं गुणप्रकृतिरज्ञगृहीतपादा सत्यं भयादिवगुणेभ्यौ रुक्रमान्तः शेते समुद्र उपलम्भनमात्र आत्मा नित्यं कदिन्द्रियगणैकृतविग्रहस्त्वं त्वत्सेवकैर्नृपपदं विदुतं तमोन्दं त्वत्पादपद्ममकरन्दजुषां मुनीनां वर्त्मा स्फुटं नृपशुभिर्ननु दुर्विभाव्यम् यस्मादलौकिकमिवेहितमीश्वरस्य भूमं स्तवेहितमथो अनु ये भवन्तम् निष्किञ्चनो ननुभवान्नयतोऽस्ति किञ्चिद् यस्मै बलिं बलिभुजोऽपि हरन्त्यजाध्याः न त्वा विदन्त्य सुतृपोऽन्तकमाढ्यदान्धाः प्रेष्टो भवान् बलिभुजामपि तेऽपि तुभ्यम् त्वं वै समस्तपुरुषार्थमयः फलात्मा यद्वाञ्छया सुमतयो विसृजन्ति कृत्स्नम्
तेषां विभो समुचितो भवतः समाजः पुंसस्त्रियाश्च रतयो सुखदुःखिनोर्न त्वं नस्तदण्डमुनिभिर्गदितानुभावः आत्मात्मदश्च जगतामिति मे वृतोऽसि हित्वा भवद्भ्रुव उदीरितकालवेग द्वस्ताशिषोब्जभवनाकपतीन् कुतोऽन्ये जाढ्यं वचस्तव गदाग्रजयस्तु भूपान् विद्राव्यशाङ्गनिनदेन जहर्तमां त्वं सिंहो यथा स्वबलिमीश पशून् स्वभागम् तेभ्यो भयाद्यदुदधिं शरणं प्रपन्नः यद्वाञ्छया नृपशिखामणयोऽङ्गवैन्य जायन्तनाहुषगयादय ऐकपत्यं राज्यं विसृज्य विविशुर्वनमम्बुजाक्ष सीदन्ति तेनुपदवीं त इहास्थिता किम् कान्यं श्रयेत तव पादसरोजगन्धं माघ्राय सन्मुखरितं जनतापवर्गं लक्ष्मालयं त्वविगणय्यगुणालयस्य मर्त्या सदोरुभयमर्थविविक्तदृष्टिः त्वं त्वानुरूपमभजं जगतामदीशम् आत्मानमत्र च परत्र च कामपूरम् स्यान्मे तवाङ्घ्रिररणं श्रुतिभिर्भ्रमन्त्याः यो वै भजन्तमुपयात्य नृतापवर्गः तस्याशुरच्युत नृपा भवतोपदिष्टाः स्त्रीणां गृहेषु खरघोष्वबिडालभृत्याः यत्कर्णमूलमरिकर्षणनोपयायात् युष्मत्कदा मृडविरिञ्च सभासु गीता त्वक्ष्मश्रुरो मनख केशपि नद्धमन्तक मांसास्तिरक्तकृमिविट्कफपित्तवातम् जीवच्छवं भजति कान्तमतिर्विमूढा या ते पदाब्जमकरन्दमजिघ्रति स्त्री अस्त्वम्बुजाक्ष मम ते चरणानुरागः आत्मनृतस्य मयि चानतिरिक्तदृष्टेः यर्ह्यस्य वृद्धय उपात्तरज्योतिमात्रो मामीक्षसे तदुहनः परमानुकम्प नैवालीकमहं मन्ये वचस्ते मधुसूदन अम्बाया इव हि प्रायः कन्याया स्याद्रति क्वचित् व्यूढायाश्चापि पुंश्चल्याः मनोभ्येति नवं नवं बुधो सतीं न बिभ्रियात् तां बिभ्रद्दुभयच्युतः श्रीभगवानुवाच साध्व्येतच्छ्रोतु कामैस्त्वं राजपुत्रि प्रलम्भिता मयोदितं यदन्वाथ सर्वं तत्सत्यमेव हि यान्यान् कामयसे कामान् मय्यकामाय भामिनी सन्ति ह्येकान्तभक्तायाः तव कल्याणि नित्यदा उपलब्धं पतिप्रेम पातिव्रत्यं च तेन घे यद्वाक्यैश्चाल्यमानायाः न धीर्मय्यपकर्षिता ये मां भजन्ति दाम्पत्ये तपसा व्रतचर्यया कामात्मानोपवर्गेशं मोहिता मम मायया मां प्राप्यमानिन्यपवर्गसम्पदं वाञ्छन्ति ये सम्पद एव तत्पतिं ते मन्दभाग्यानिरयेऽपि ये नृणां मात्रात्मकत्वान्निरयः सुसङ्गमघ दिष्ट्या गृहेश्वर्यसकृन्मयि त्वया कृतानुवृत्तिर्भवमोचनीखलैः सुदुष्करासौ सुतरां दुराशिषो ह्यसुम्भरायान् कृतिञ्जुषस्त्रियाः नत्वा दृशीं प्रणयिनीं गृहिणीं गृहेषु पश्यामि मानिनियया स्वविवाहकाले प्राप्तान् नृपानवगणय्यरहो हरो मे प्रस्थापितो द्विज उपश्रुत सत्कथस्य भ्रातुर्विरूपकरणं युधि निर्जितस्य प्रोद्वाहपर्वणि च तद्वदमक्षगोष्ठ्यां
दुःखं समुत्तमसहोस्मदयोगभीत्या नैवाब्रवी किमपि तेन वयं जितास्ते दूतस्त्वयात्मलभने सुविविक्तमन्त्रः प्रस्थापितो मयि चिरायति शून्यमेतत् मत्वा जिहास इदमङ्गमनन्ययोग्यम् तिष्ठेत तत्त्वयि वयं प्रतिनन्दयामः श्रीशुक उवाच एवं सौरथसंलापैः भगवान् जगदीश्वरः स्वरतो रमया रे मे नरलोकं विडम्बयन् तथा न्यासामपि विभुः गृहेषु गृहवानिव आस्थितो गृहमेधीयान् धर्मान् लोकगुरुर्हरिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णरुक्मिणीसंवादो नाम षष्टितमोऽध्यायः।